3षष्टितमः सर्गः मधुवनभङ्गनिवेदनम्। ततो मूर्ध्ना निपतितं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयोः पतितो मम। प्रभयं ते भवेद्वीर सर्वमेवाभिधीयताम्। स तु विश्वासितस्तेन सुग्रीवेण महात्मना। उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत्। नैवक्षरजसा राजन्न त्वया नापि वालिना वनं निसृष्ट पूर्वं हि भक्षितं तच्च वानरैः। एभिः प्रदर्शिताश्चैव वानरा वनरक्षिभिः। मधुन्यचिन्तयत्रेमान् भक्षयन्ति पिबन्ति च। शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे। निवार्यमाणास्ते सर्वे भ्रुकुटिं दर्शयन्ति हि। इमे हि संरब्धतरास्तथा तैः सम्प्रदर्शिताः। वारयन्तो वनात्तस्मात् क्रुद्धैर्वानरपुङ्गवैः। ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभा। संरक्तनयनैः क्रोधाधरयः प्रविचालिताः। पाणिभिर्निहता केचिज्जानुभिराहताः। प्रकृष्टाश्च यथा कामं देवमार्गं च दर्शिताः। एवमेते हताः शूरा त्वयि तिष्ठति भर्तरि। कृत्स्नं मधुवनं चैव प्रकामं तैः प्रभक्ष्यते। एवं विज्ञाप्यमानं तु सुग्रीवं वानरर्षभम् अपृच्छत् तं महाप्राज्ञो लक्ष्मणः परवीरः। किमयं वानरो राजन् मनपः प्रत्युपस्थितः। कं चार्थमभिनिर्दिश्य दुःखितो वाक्यम् अब्रवीत्। एवमुक्तः सुग्रीवो लक्ष्मणेन महात्मना। लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः। आर्यलक्ष्मणसम्प्राह वीरोदरिमुखः कपिः। अङ्गदप्रमुखैर्वीरैर्भक्षितं मधुवानरैः। वनं यदभिपन्नं तैः साधितं कर्म वानरैः। दृष्टा देवी न सन्देहो न चान्येन हनुमता। न ह्यन्यः साधने हेतुः कर्मणोऽस्य हनुमतः। कार्यसिद्धिर्मतश्चैव तस्मिन् वानरपुङ्गवे। व्यवसायश्च वीर्यं च श्रुतं चापि प्रतिष्ठितं। जाम्बवान् यत्र नेता स्याद् अङ्गदश्च महाबलः। हनूमांश्चाप्यधिष्ठाता न यस्य गतिरन्यथा। अङ्गदप्रमुखैर्वीरैः हतं मधुवनं किल। वारयन्तश्च सहितात् तदा जानुभिराहताः। एतदर्थमयं प्राप्तो वक्तुं मधुरवागिः। नाम्ना दधिमुखो नाम हरिः प्रख्यातविक्रमः। दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः। अभिगम्य तथा सर्वे पिबन्ति मधुवानराः। न चाप्यदृष्ट्वा वैदेहीं विश्रुताः पुरुषर्षभा। वनं दत्तवरं दिव्यं दर्शयेयुर्वनौकसः। ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः। श्रुत्वा कर्णसुखां वाणीं सुग्रीववदनाच्युताम्। प्राहृष्यत भृशं रामो लक्ष्मणश्च महाबलः। श्रुत्वा दधिमुखस्येतं वचनं सम्प्रहृष्य सः। उत्तरं वनपालं च सुग्रीव प्रत्यभाषत। प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः। मर्शनीयं च मे तेषां चेष्टितं कृतकर्मणाम्। इच्छामि शीघ्रं हनुमत्प्रधानान् शाकामृगांस्तान् मृगराजदर्पान्। द्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीताधिगमे प्रवृत्तिम्। प्रीतिस्फीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थो वानराणां च राजा। अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाहवोरासन्नाम सोऽतिमात्रं ननन्द। इति श्रीमद् रामायणे सुन्दरकाण्डे 3षष्टितमः सर्गः।